सरागलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकं गिरागुरुं श्रियाहरिं जयन्ति यत्पदार्चकाः नमामि तं गणाधिपं कृपापयः पयोनिधिम् गिरीन्द्रजामुखाम्बुज प्रमोददानभास्करं करीन्द्रवक्त्रमानताघ सङ्घवारणोद्यतं सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम् सुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनम्रपङ्क्तये चकासतं चतुर्भुजैर्विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम् नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजोलसत्सृणिं विकारशून्यमानसैः हृदा सदा विभावितं मुदा नमामि विघ्नपम् श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपं रमाधवादिपूजितं यमान्तकात्मसम्भवं समाधिषड्गुणप्रदं नमाम्यहं विभूतये गणाधिपस्य पञ्चकं नृणामभीष्टदायकं प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रगीतवैभवाजव चिरायुषोऽधिकः श्रियः सुसूनवो न संशयः इति श्रीजगद्गुरु श्रीसच्चिदानन्द शिवाभिनव नृसिंहभारती स्वामी विरचितं श्रीगणाधिपपञ्चरत्नं सम्पूर्णम्।